सद्योजातं प्रवध्यामि सद्योजाताय वै नमो नमः। भवे भवेनादिभवे भवस्वमान् भवद्भवाय नमः। विकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्रोपेभ्यः। ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओं कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। ओं तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात्। ओं नमो भवाय च रुद्राय च नमः सद्भाय च पशुपते च नमो नीलग्रीवाय च स्थितिकण्ठाय चित्तकेशाय च नमः सहस्राक्षाय च सदन्वने च नमो गिरिसाय च शिविष्टाय च नमो मीरुष्टमाय च शमुते च नमो रस्पाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृत्तप्रथमाय च नमः सवे च धिराय च नमः शीघ्रियाय च सेभ्याय च नमो वद्वर्याय च कल्याय च नमः सोदस्याय च देविद्वाय च नमो पगुरमानाय च विन्दते च नमः किरके च प्रकृतिके च नमो वक्रिकेभ्यो देवानागुम्भ्यः नमो विशीनकेभ्यो नमो विचिन्तकेभ्यः नमः निधेभ्यो नमः मीवत्केभ्यः द्रापयन्दसस्पते दरिद्रं निरलोहिताय येषां पुरुषाणामेषां पशूनां मा भेद्मारोमो येषां किञ्चनामधयादे रुद्रशिवातनो रुद्रस्य भेषजे तयानो मृदीवसे तपसे कपर्दिने क्षयद्वीराष्ट्रं नमस्पेते अस्तु रक्षाचनो अधि च देवब्रूहि सर्मयस्य द्विवराः स्तुहि सदं कर्तसदं युवानं रघन्नवेम बपहत्नमुग्रं राजरित्रे देवपन्तु सेनाः परिणो रुद्रस्याय तर्पणक्तपरिद्वेषधर्मद्रकायोः अवस्थिरामकपत्मेत्वस्तोकाय धनयाय मृडयामीडुष्टमशिवतमशिवो नः सुमना भव विज्यन्दनकवच्चिनो विशल्यो भानवागं मुदा अनेसन्नस्य शवापर्षनिषङ्गतिः याते तन्मेदुष्टमहस्ते बभूवते तनः तयास्मान् विस्पदत्वमेक्मया परिपूजा नमस्ते अस्वाय धायानातताय दृष्टवेः उपाभ्यामतते नमो बाहुभ्यां तव तन्मने वारे अस्मिन्निदेहितं सम्भवे नमः नमस्ते विश्वेश्वराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सद्वेश्वरा सदाशिवाय श्रीमन्महादेवाय नमः। वाय नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां नमः सेभ्याय च नमः वद्वर्याय च कल्याय च नमः सोदस्याय च दीप्त्याय च नमो वगरमानाय च विन्दते च नमः किरके च प्रकृतिके च नमो वक्रिकेभ्यो देवानागुम्भ्यः नमो विशेनकेभ्यो नमो नमामीवत्केभ्यः द्रावयन्दसस्पते दरिद्रं निरलोहिता येषां पुरुषाणामेषां पशूनां मा भेद्मारो मो येषां किञ्चनामदयादे रुद्रशिवाधनो शिवा विस्पाहवेषजे शिवा रुद्रस्य वेषजे तयं मृगन्नभीम मुपहत्नमुग्रं मुढाचरित्रे अन्यन्तो अस्मिन्निव बन्तु सेनाः परिणो रुद्रस्याय दुर्भक्तपरिद्वेषस्य दुर्मद्रकायोः अवस्थिरामकवप्यहामि त्वस्तोकाय धनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमना भव विज्यन्दनकवर्जिनो विशल्यो भानवागं तथा अनेसन्नस्य शवास्मान् विस्पदत्वमयक्मया परिपूजा नमस्ते अस्माय धायानातताय दुष्टवेः वाभ्यामतते नमो बाहुभ्यां तव तन्मने